श्री गणेशाय नमः। श्री परमात्मने नमः। आयुर्द्रोण सुते श्रियो दशरथे शत्रुक्षयो राघवे ऐश्वर्यं नहुषे गतिश्च पवने मानश्च दुर्योधने शौर्यं शान्तनवे बलं हलधरे सत्यं च कुन्ती सुते विज्ञानं विदुरे भवन्तु भवतां कीर्तिश्च नारायणे। सर्वेभ्यो सादरं स्वागतम् अभिनन्दनं च व्याहरामि। एवं अस्माकम् इत्यस्य माइक्रो टीचिंग विषये इत्यस्य निर्देशिकायाः परम पूज्याः अस्माकं गुरुवर्याः मान्याः श्री मीनाक्षी सिंह रावत महोदयस्य अहं वारं वारं प्रणमामि। भवतां समीक्षे मया एकः प्रश्नः सञ्जातः। प्राणिषु प्राणिमात्रे बोधो कस्मात् कारणात् जायते। प्राणिमात्रे बोधो कस्मात् कारणात् जायते। ध्वनिः आयाति? जी आम आयति। या यो उत्तरं जानाति ते हैंड राइजम हस्तोत्थापय कर्तुं शक्नुवन्ति। अन्ये कोऽपि? आलोक महोदयः हस्तम् उत्थाय। अन्ये कोऽपि? प्रश्नः एकं वारम् अहं कथयामि। प्राणिमात्रे बोधो कस्मात् कारणात् जायते। आलोक महोदयः भवान् कथयतु। महोदय आत्मनः जायते। भार्गव महोदय भवान् कथयतु। धन्यवाद महोदय। प्राणी मात्र जी एक बार मदीयः प्रश्नः वर्तते। प्राणिमात्रे बोधो कस्मात् कारणात् जायते। जी एकम प्रमुखं कारणम् अस्ति यद प्राणी मात्र का बोध अगर किसी को कराना है तो उसके लिए शब्द का बोध आवश्यक है। शब्द ज्ञान का होना अति आवश्यक है, उससे बोध होता है। अत्र द्वयोः उत्तरः अस्माकं प्राप्नुवन्। आत्मनः शब्दस्य सम्बन्धः बुद्ध्यां वर्तते। अतः प्राणिमात्रे बोधो बुद्ध्याः कारणात् जायते। सम्यक्? आम् महोदय। मदीयः द्वितीयः प्रश्नः अस्ति। नियमाः इत्यर्थे संस्कृत भाषायां के पर्यायवाचिनः सन्ति? श्रूयताम्? आम् आम्। ये जानन्ति ते कथयति। नियमाः इत्यस्य कृते संस्कृत भाषायां के पर्यायवाचिनः सन्ति? अवधारणं संयमः। अहं कथयामि। अनुशासनम्। एकः शब्दः अतिरिक्तं वर्तते। सिद्धान्तः। सिद्धान्तः अर्थः नियमः। सिद्धान्तकौमुदी नियमः कौमुदी। अस्तु। मदीयः अभिव्यक्तिविषयः अद्य बुद्ध्याः सिद्धान्तः अस्ति।
बुद्ध्याः सिद्धान्तः मया अद्य प्रस्तुतिः विषयो संजाता। दृश्यते महोदय सुस्पष्टम्। बुद्ध्याः सिद्धान्तोपरि कार्यं कुर्वन्ति। प्रत्येकस्य तो केचन मनीषिणः मनोवैज्ञानिकाः अभवत्। अद्य वयं तस्य नियमोपरि चर्चां करोमि, तस्य सिद्धान्तोपरि चर्चां करोमि। दृश्यते? प्रथम सिद्धान्तः स्पीयरमैनस्य द्विकारक सिद्धान्तः। स्पीयरमैन महोदयस्य मते बुद्धिः द्वयोः भागयोः विभाजिता। यथा जी फैक्टर अर्थात सामान्य कारकाः, एस फैक्टरः प्रमुख विशिष्ट कारकाः। जी फैक्टरस्य आशयो जाता यद बुद्ध्यां मूलभूत कारकाः। मया ध्वनिः आयाति न? बुद्ध्याः मुख्य कारकाः जी फैक्टरो भवति। यथा वाहने इंजनस्य कृते सीसी इत्यस्य प्रयोगो भवति, तो स्पीयरमैनानुसारं यद् भवति बुद्ध्या एका परिमाणं भवति जी फैक्टरः। एवं सः अकथयत् बुद्ध्याः जी फैक्टरः सामान्य बुद्धिः जन्मजाताः भवति, अर्थात एषु केनापि प्रकारेण वयं वृद्धिः कर्तुं न शक्नुवन्ति। सुस्पष्टम्? एवं अन्य कारकाः एस कारकाः अर्थात विशिष्ट कारकाः। यथा इत्यस्य प्रयोगे कार्य क्षेत्रस्य विशेषे भवति, अर्थात वयं वच्मि, अहं वच्मि, भवान् शृणोतु, सम्यक्तया मस्तिष्के स्थापयतु। केचन संगीते, केचन क्रीडायां, केचन पाठनात् प्रवीणः संजातः। तो यो यस् ये कार्यं कुर्वन्ति तस्य कृते एस् कारकाणि भवन्ति। मया एकः प्रश्नः वर्तते, भवान् सर्वे शृणोतु। यथा जी फैक्टरः अर्थात सामान्य बुद्धिः जन्मजाताः भवति, एस फैक्टर एस कारकाणि ये भवन्ति, तस्य वृद्धिर् शक्नोति न वा? यथा अहं वच्मि,
एस् कारकः विशिष्टः बुद्ध्याः कारणो सञ्जाता तस्य कृते एस् कारकस्य वृद्धिर् भवितुं शक्नुवन्ति। आम् महोदय। कथं प्रकारेण? कथयतु महोदय, कथं प्रकारेण? महोदय तत्र अहं दृश्यामि स्क्रीन् मध्ये कारक एस् कारकस्य कारण तत्र लिखति गणित संगीत भाषा इत्यादि। केचन अन्याः एस् विशिष्ट बुद्ध्याः वृद्धिं भवितुं शक्नुवन्ति। भवितुं शक्नोति महोदय। यथा अहं पूर्वम् अकथयम् यथा विशिष्ट बुद्ध्याः विशिष्ट कारकाः सम्बन्धः भवति विशिष्ट क्षेत्राणि यथा संगीत क्रीडनं गणिते संगीते इत्यादि। यथा अस्माकं बुद्ध्या केचन न प्रविष्टुं शक्नुवन्ति, यथा पाठनात् कोऽपि कस्य जिज्ञासा न भवति तर्हि बलपूर्वात् अथवा बलात् इच्छाशक्त्याः सह तस्य विधिं अभ्यासं कुर्वन्ति। अस्य कारणात् अतएव सिद्धः एस् कारकस्य अभ्यासेनैव अहं व्यवहारे प्राप्नुवन्ति। सम्यक् आयाति? आमां महोदय एकः प्रश्नः अस्ति। आमां महोदय यथा भवान् उक्तवान् कि विशिष्ट बुद्धि कृते गणित संगीत अस्ति, परन्तु कोऽपि अपरः एव भविष्यति कारण तस्य कारणम्। आमामाम् अहं अतएव अकथयम् यथा कस्य व्यक्तेः जिज्ञासायां बाल्यकालादेव संगीते भवति। आमामामाम् आम् महोदय, धन्यवादः। अन्य एल् थर्स्टोन् इत्यनेन महोदयेन सिद्धान्तः वर्तते मानसिक क्षमता सिद्धान्तः। अस्य प्रमुखः सिद्धान्तः 7 भागैः विभाजितः। यथा सः अकथयत् यथा बुद्धिः एकतत्त्वः पूर्व तत्त्वस्य पूर्व स्पियरमैनस्य खण्डनं भवेत्। अत्र थर्स्टोन् महोदयस्य बुद्धिः एकसिद्धान्तस्य खण्डनं भवति। सः अकथयत् बुद्ध्याः एकः तत्त्वेन न निर्मिताः अनेकानां स्वतन्त्रतत्त्वानां मिलिताः बुद्ध्याः भवति। यथा 7 भागाः एवं क्रमेण वर्तते। वाचिक बोधः अर्थात् कस्य वाचिक बोधः बुद्धि भवति तो मस्तिष्कस्य अंशे यो कथयति तस्य वयं सम्यक्तया आत्मसातं करोति। द्वितीयं वर्तते शब्दप्रवाहः। शब्दप्रवाहः अर्थात् भाषायां गतिः, भाषायां क्लेशं न आयाति। यस्य शब्दप्रवाहः बुद्ध्याः भागः दृढो भवति तस्य शब्दप्रवाहः। संख्याक्षमतायाः अस्य आशयः केवलं संख्यायाः गणितस्य कृते न अपितु दैनन्दिन व्यवस्थायां यथा वयम् अस्माकं प्रकोष्ठे को सामग्री कुत्र कुत्र वसति इत्यादि। स्थानिक क्षमता भवति यद मया पूर्वं कोऽपि चित्रं दृष्टवान् तो अद्य अहं सोचयामि तस्य चित्रे कानि कानि वर्णानि सन्ति, कस्य प्रकारेण तत्र
को व्यक्ति जातः इति स्थानिक क्षमता। स्मृतिः अर्थात स्मृतिः रटन विद्या अर्थात कोऽपि कारणात् अस्य स्मृति द्वारा मया द्रष्टव्यम्। प्रतीतिवेगः अर्थात् प्रेजेंट माइंड इत्यस्य कृते अपि भवितुं शक्नुवन्ति। ज्ञातुं यो सामग्री ज्ञातवन्तः तस्य कृते तस्य बुद्ध्याः स्फुरितवान्। तर्कः अर्थात् यो जानाति तस्य सिद्धान्तानुसारेण प्रश्नं करोति। तो थर्स्टोन महोदयस्य कृते सप्त पदार्थानां मिलित्वा बुद्धेः निर्माणं भवति। एवं यः तत्त्वः न्यूनाधिकं यत्र यत्र भवेत् तस्य अनुसारेण तस्य बुद्ध्याः विकसितुम् अर्हति। यथा वाचिककोशः यस्य पार्श्वे अधिकः वर्तते स वाचालः अस्ति। स्मृत्याः कोशः यस्य प्रमुखाः सञ्जाता तस्य स्मृत्याः दृढो भवति। अत्र केचन प्रश्नाः सन्ति। अत्र एतदनन्तरं गिल्फोर्डस्य बुद्धिसंरचना प्रतिरूपं। गिल्फोर्डस्य बुद्धिः 3 आयामेषु विभक्ता अर्थात् संचालनानि। गिल्फोर्डस्य घटकरूपेण अपि यथा मेटा घटक इति नाम्ना अपि तस्य सिद्धान्ताः प्रचलिताः। अस्य सिद्धान्तः तरल बुद्ध्यां समाधानस्य उपयोगिनः सन्ति। यथा अस्माकं जीवने या कस्य जीवने कोऽपि कारणात् प्रतिकूल परिस्थिति आयाति तस्य संचालनानि अथ अहं किं कुर्वन्ति अहं किं करोमि एतस्य समाधानस्य काल्पनिक रूपेण समाधानम् आयाति इति प्रथम सिद्धान्तः। द्वितीयः किं विषये अर्थात् केन प्रकारेण अहं कस्य कारणात् तस्य काल्पनिक समाधानं अर्हति। तस्य कृते उत्पादाः किं परिणामो जायते अहम् एतस्य क्रियां करोमि तस्य किं परिणामं जायते समस्याः समाधानं भवति न वा। एवं प्रकारेण अस्य सिद्धान्तः। कस्य मया एका प्रश्नः सञ्जाता कि एतदनन्तरं समयस्य अभावः अस्ति। पियाजेः बुद्ध्याः विकासात्मक सिद्धान्ताः। जीन पियाजे महोदयस्य मते बालकस्य 4 चरणासु बुद्धि विकासः भवति। यथा संवेदी चालक अवस्था एतत् जन्मात् 2 वर्षतः भवति। अस्य अवस्थायां बालकः द्रष्टुं संवेदात्मक भावनात्मक रूपेण पोषितः। द्वितीयः पूर्व अवधारणा चरणम् अर्थात् 2 वर्षतः 7 वर्षपर्यन्तं बालः ये शृण्वन्ति ये दृश्यति तस्य स्वयमेव अवधारणं कुर्वन्ति। तस्य कृते भवान् सर्वे दृष्टवान् 2 वर्षतः 7 वर्षपर्यन्तं व्यक्तिः अटेन्शन इति गृहीत्वा शक्नुवन्ति। तृतीयः अत्र प्रिंट मिस्टेको जायते परञ्च अत्र भवति मूर्त संक्रियात्मक अवस्था अर्थात यो दृश्यति श्रुणोति तस्य यो न दृष्टवान् तस्य प्राप्तुम् इच्छितुं जिज्ञासुं भवति। औपचारिक संचालन पदं 11 वर्षाणाम् अनन्तरं भवितुम् अर्हति। कस्य कोऽपि प्रश्नाः वर्तन्ते?
नास्ति महोदय, स्टर्नबर्गस्य सम्यक् जाता। स्टर्नबर्गस्य त्रिषु त्रिकबुद्धिषु सिद्धान्ताः। रोबर्ट् स्टर्नबर्गस्य इत्यनेन बुद्धिः त्रयः भागाः विभक्ताः: घटकबुद्धि, अनुभवबुद्धि, व्यावहारिकबुद्धि। घटकबुद्ध्याः तात्पर्यं यत्र भवति यथा बुद्ध्याः। अच्छा, मया भवताम् एकः प्रश्नः सञ्जायते। बुद्ध्याः जन्मजाताः न्यूनाधिक भवन्ति न वा? आं महोदय, न्यूनाधिकं भवति। तो बुद्ध्याः न्यूनाधिकं भवति। अस्य एव कृते घटकबुद्ध्याः सिद्धान्तः। घटकबुद्ध्याः बुद्ध्याः तरलस्य स्तरे यो समायोजनं जाता तस्य बुद्धिषु के घटकाः सन्ति, कस्मात् घटकात् न्यूनाधिकं भवति। अस्य कृते अनुभव बुद्धिः। तो अनुभव, मया एकः प्रश्नो वर्तते, अनुभवः कं कथयति? आत्मज्ञान। महोदय, अनुभवस्य कृते कोऽपि कार्यम् अस्ति चेत् तर्हि तस्य ज्ञानम् एव पूर्वमेव प्राप्स्यते चेत् तर्हि तस्य कार्यस्य अनुभवः एव जातः। आम्। अच्छा, एकः प्रश्नः एतत् सम्बद्धः। अनुभवः कार्यादेव भवन्ति अथवा विचारादेव श्रुतिरेव भवति? उभयोः एव। महोदय, विचारादेव श्रुतिरेव भवति। आम् आम् आम्। यथा अहं कोऽपि क्रिया न अकरिष्यत्, परञ्च मया श्रुतवान् कि अग्नेः हस्तं दग्धः, तो अहं तु तस्य कृते अपि अनुभवः भवति। अनुभव परञ्च महोदय, यदा अहं सः कार्यं न कृतवान् तर्हि तस्य कोऽपि पूर्णतः अनुभवः न प्राप्स्यामि। किं सत्यम् अस्ति एव न वा? आम्। यदि अहं केवलं मनसा एव तस्य चिन्तयामि, केवलं मनसा एव तस्य कोऽपि, परञ्च अहं स्वव्यवहारेण तस्मिन् कार्ये कोऽपि पूर्णं न करोमि चेत् तर्हि तस्य पूर्णज्ञानम् एव अनुभवः एव जातः। आम् भवति। यथा एतदवसरं बुद्ध्याः अवसरः, बुद्ध्याः यो कथयति घटकबुद्ध्याः। यथा बुद्ध्याः पूर्वकालादेव संस्काराः संस्कारितः भवति। यथा बाल्यकाले एव कोऽपि बालकाः केचित् कार्यस्य प्रति निषेधबुद्ध्याः एव अवधारितः न वा? पूर्वकालादेव संस्कारात् कस्य कोऽपि बालकाः श्रद्धावान् भवति, स गुरोर्वाक्यम् अवधारितं तस्य कार्यं न करोति। आयाति? एकं प्रश्नमस्ति। आमाम्। यस्य कोऽपि जनस्य व्यक्तेः यदि बुद्धिः अस्ति तदैव ज्ञानम् अनुभवं भवति, या बुद्धिः नास्ति तदपि भवति? आम्। भवतां प्रश्नः अस्माकं सञ्जाता कि बुद्ध्याः अनुभवस्य कारणं भवति न वा, कि कोऽपि अनन्तरं वस्तुः अनुभवस्य कारणं भवति? जी महोदय, मम प्रश्नः जी प्रश्नस्य अर्थः यः अस्ति कि बुद्धि एव यदि अस्ति कस्यापि तदैव अनुभवम् अन्यान्य क्रियाणि भवति, या बुद्धेः परे अपि भवति? आम्। एतस्य मध्ये यथा बुद्धेः अनुभवस्य प्रमुखकारकाः सन्ति, यथा मानवेषु कबूतरेषु अपि, है न, बिडालः अपि कोऽपि, परञ्च बुद्धेः कारणः एतद् भिन्नं वर्तते। यथा बुद्धेः आत्मनः एव सञ्जायते, परञ्च बुद्धिः अस्माकं चेतनोपरि विशिष्टाः प्रभावाः भवति। अतः बुद्ध्यामेव कस्मात् कारणात्, यदा भवान् शारीरिक माध्यमेन अनुभवं करोति,
कस्मात् कारणात् बुद्ध्याः संजाताः। आम् महोदय, बुद्धि एव कारणात् परम्पराया रूपेण या वास्तविक रूपेण? परंपराया रूपेणापि वास्तविक रूपेणापि व्यवहारिक रूपेणापि यदि अहं केवल सामान्य रूपेण अपि अस्य कोऽपि जनाः यदि पृच्छति कि बुद्धिः अस्ति तस्य मस्तके एव नास्ति, अस्य विषयस्य विचारः भवति तदा किम् उत्तरम् सम्यक् भवति। यथा जनाः अकथयत् कि तस्य तो बुद्धिरेव नास्ति, एवं प्रकारेण? आम् आम् आम्, तो बुद्ध्याः घटकाः भवन्ति। यथा कोऽपि स्वच्छ कार्ये दक्षाः न सन्ति, यथा मन्दिरे कोऽपि सेवकः दक्षाः शुचिकार्ये दक्षाः न भवन्ति, तस्य बुद्धिघटकाः प्रभेदाः भवन्ति, तस्य जागृति न भवति। एवं आलस्य एव कारणात् या मनसि कोऽपि अन्य विचारः एव तत्र कारणात् भवति। धन्यवादः महोदय। जिज्ञासा तो अन्यापि अस्ति, परञ्च समस्या अभावः अस्ति, तदा अहं मिलित्वा तदा अस्य विचारे अपि अन्यान्यानि अस्य उदाहरणानि। आम् आम् महोदय। एतदनन्तरं हावर्ड् गार्डनरस्य बहुबुद्धिसिद्धान्तः। एतद् महोदयानुसारेण बुद्ध्याः प्रभेदो भवति। कश्चन व्यक्तेः पार्श्वे भाषिक बुद्धिः अपि, स भाषिकशास्त्रे नैपुण्यं जायते, भाषिकशास्त्रस्य प्रभावे तस्योपरि प्रमुखतया भवति, या अनेकेषु भाषासु विशिष्टा तत्रैव अंतर्गते संचालनस्य इच्छा भवति। द्वितीयः तार्किक गणितीय बुद्धि। तार्किक बुद्ध्या अर्थात् सव्यवस्थापने स अद्यैव श्वः परश्वः से कार्यस्य नियोजनं कर्तुं शक्नोति। तृतीयः दृग्स्थानिक बुद्धि। दृग्स्थानिक बुद्धि यथा मया पूर्वं चर्चितं, कोऽपि वस्तून् अदृशं परञ्च तस्य कारणात्, तो एतद् भाषिक बुद्ध्या अर्थात् शाब्दिकाः लैंग्वेज रीडराः ये ट्रांसलेटं कुर्वन्ति। तार्किक गणितीय बुद्ध्याः अर्थात् कर्मचारिणः, मैनेजरः इत्यादि। दृग्स्थानिक बुद्ध्यां यथा पायलेटः, चित्रकारः, मूर्तिकारः, येषां पार्श्वे दृग्स्थानिक बुद्धिः अपि, अर्थात् कोऽपि चित्रस्य कार्यादेव भवति। तृतीय शरीरगति बुद्धिः, अर्थात् मस्तिष्कादेव तस्य शरीरस्य शैथिल्यं जायते। यथा शल्यचिकित्सायां, प्राचीन शल्यचिकित्सायां ऑपरेशन इत्यस्य कृते मस्तिष्कादेव अनुभवस्य शरीरे शैथिल्यं जायते। संगीत बुद्धि, संगीतात्मक बुद्धि, संगीतेव रुचि, संगीतस्य मर्मो यो जानाति। पारस्परिक बुद्धि अर्थात परस्परं विना अनुभवेन, महोदय यस्य प्रश्नो संजातः तस्य अपि अस्य एव अस्मिन् एव सिद्धान्ते उत्तरं भवति। पारस्परिक बुद्ध्याः यो अनुभवः न क्रियते, कश्चन व्यक्तेः भावनया इच्छा वर्तते, पारस्परिक बुद्धि अयं कथ्यते कि बिना अनुभवेन कस्मात् अन्य व्यक्तेः भावनया प्राप्नुवन्ति। प्रकृतिवादी बुद्धि अर्थात प्रकृत्यां शान्तिं प्राप्नुवन्ति। प्रकृतेः उदाहरणं दत्वा काव्यं करोति, अथवा प्रकृति माध्यमेन एव जीवनस्य प्रश्नानां समाधानं करोति। अस्य कस्य कोऽपि प्रश्नाः सन्ति सम्पूर्ण पाठविषये? कोऽपि न्यूनाधिक प्रश्नाः सन्ति? वयं च निष्कर्षः, एतदनन्तरं निष्कर्षः। बुद्धिः एकः
वस्तून् सकलस्य रूपेण न संभवति, अस्य सिद्धान्तस्य चर्चां वयं न कर्तुं शक्नोति। यह एको तत्त्वो जायते, यह पदार्थ रूपेण अस्माकं पार्श्वे न वर्तते, यह तत्त्वरूपेण एक अर्थात हाड मांसस्य अन्तः तत्त्वरूपेण विद्यमानाः भवन्ति, यो आधारितः भवन्ति अस्माकं मस्तिष्क मध्ये। एवं बहूनि मनोवैज्ञानिकानि मनीषीन् द्वारा एतस्य विवेचनं भवति यथा यथा मत्यानुसारेण। एवं यथा वयं जानीमः बुद्ध्याः जन्मजातादपि बुद्धिमानं तु भवेत्, परञ्च मन्दबालकाः अपि अभ्यासेनैव, कस्य प्रोत्साहनेन एव, अभ्यासेनैव अपि विकसितुं भवति। एवं बुद्ध्याः यथा वयं अकथयं पूर्णमाध्यमेन कोऽपि न जानन्ति, अद्य समये अपि बुद्ध्योपरि भवति परीक्षणम्। एवं सर्वश्रेष्ठ बुद्ध्याः स एव मन्यते यो सामाजिक भावनात्मक बुद्धिरूपेण भवति। यथा यः अस्माकं निर्देशिका महोदयः कथयति, भाव हीनानां व्यक्तीनां पार्श्वे अस्माकं समाजस्य दायित्वं नोचितं। तो सामाजिक भावनात्मक अथवा यो निराक्षरम एव, यथा अस्माकं प्रधानमन्त्रिणः स सामाजिक भावनया माध्यमेन जनाः प्रीतिं प्राप्नुवन्ति। एवं बुद्धेः मुख्य प्रयोजनं जीवन व्यवस्थापनम् एवं परोपकाराय, पारस्परिक सामञ्जस्याय एवं सद् असद् इत्यस्य विवेचनार्थे बुद्धेः आवश्यकता वर्तते। धन्यवादाः।